योऽसौ तपन्नुदेति योऽसौ तपन्नुदेति योऽसौ तपन्नुदेति योऽसौ तपन्नुदेति योऽसौ तपन्नुदेति सर्वेषां भूतानां प्राणानादायोदेति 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 मामे प्रजायामापशूनां मामे प्रजायामापशूनां मामे प्रजायामापशूनां मामे प्रजायामापशूनां मामे प्रजायामापशूनां मम प्राणानादायोदगाः मम प्राणानादायोदगाः मम प्राणानादायोदगाः मम प्राणानादायोदगाः मम प्राणानादायोदगाः असौ योऽस्तमेति असौ योऽस्तमेति असौ योऽस्तमेति असौ योऽस्तमेति असौ योऽस्तमेति सर्वेषां भूतानां प्राणानादायास्तमेति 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 मामे प्रजाधामापशूनां मामे प्रजाधामापशूनां मामे प्रजाधामापशूनां मामे प्रजाधामापशूनां मामे प्रजाधामापशूनां मम प्राणानादायास्तङ्गाः मम प्राणानादायास्तङ्गाः मम प्राणानादायास्तङ्गाः मम प्राणानादायास्तङ्गाः मम प्राणानादायास्तङ्गाः असौ च आपूर्यति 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 सर्वेषां भूतानां प्राणैरापूर्यति सर्वेषां भूतानां प्राणैरापूर्यति सर्वेषां भूतानां प्राणैरापूर्यति सर्वेषां भूतानां प्राणैरापूर्यति सर्वेषां भूतानां प्राणैरापूर्यति